सन्नो अस्तु द्विपदेः सञ्चतुष्पदे ओम शांति शांति शांति। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादौ स भूमिं विश्वतो कृत्वा अतितिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यस्य भव्यम् उदामृतमस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायाञ्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्वउदेत् पुरुषः पादोऽस्येह भवात्मनः ततो विश्वं विक्रामतो शासनानशने अभि तस्मात् विराट जायेता विराजो अधिपुरुषः सदातो अत्यर्चिता पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञवदन्वदा वदन्तोऽस्यासीदाज्यम् ग्रीष्मयुद्मशरद्दविः सप्ताशासान् परिदयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबध्नं पुरुषं वशुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता शाध्यारुषयश्चये तस्मात् यज्ञाः सर्वहुतः जग्रे तस्मात् तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो जग्रे तस्मात् अजावयः विकल्पयन् मुखं किमस्य को बाहो कावोरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत श्रोत्रश्च अग्निश्च प्राणाद् वायुरजायत नाभ्या आसीदन्तरिक्षं शेषणोऽध्यो समवर्तत द्राहात् तथा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा यदास्ते दाता पुरस्तादमुदा जहार शक्रप्रविद्वान् प्रचितश्रुतश्रः तमेवं विद्वानिह भवति नान्यः पन्था अभिधे यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् हेहनाकं महिमानस्य तन्ते यत्र पूर्वे साध्याः शान्तिदेवाः ॐ नमो नारायणाय अद्भुतसम्भूत पृथिव्यै रसाश्च विश्वकर्मणि समवर्ततादि तस्य त्वष्टा विदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानिह भवति नान्यः पन्था विद्यतेनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आदिपति यो देवानां